CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। एकादशः पाठः सन्निमिते वरं त्यागः। कोष्टके ख भागः। पृष्ठसंख्या 24+100। पृष्ठस्य दक्षिणतः एकं स्कैनर् अस्ति। एतस्य पाठस्य अधिकाधिकं ज्ञानाय स्कैन् कर्तुं शक्नुवन्ति। वीरवरः नाम कश्चित् राजपुरुषः राज्ञः शूद्रकस्य सेवकरूपेण नियुक्तः। तस्मै वेतनं सुवर्णचतुष्टयं दीयते। प्राप्तवेतनस्य अर्धं सः देवकार्ये नियोजयति। 1/4 दरिद्रेभ्यः वण्टयति। अवशिष्टं च 1/4 स्वपत्न्याः हस्ते अर्पयति। स्वखड्गम् आदाय अहर्निशं राजद्वारे रक्षकरूपेण स्थित्वा सः सेवां करोति। एकदा रात्रौ राज्ञः आदेशेन कञ्चित् करुणक्रन्दनध्वनिम् अनुसृत्य सः नगरात् बहिः गच्छति। एकां दिव्याभरणभूषितां कामपि रोदनपरां सुन्दरीं च पश्यति। तस्याः रोदनस्य कारणं पृष्ट्वा जानाति यत् सा राज्ञः शूद्रकस्य राजलक्ष्मीः अस्ति इति। तस्याः वचनात् शूद्रकस्य आयुः केवलं दिनत्रयम् एव अस्ति इति ज्ञात्वा सः दीर्घायुषः उपायं पृच्छति। तदा राजलक्ष्मीः अतीव दुस्साध्यम् उपायं सूचयति। तस्याः अनुसारं यदि वीरवरः स्वस्य सर्वप्रियं वस्तुं देव्यैः सर्वमङ्गलायै उपहाररूपेण समर्पयति तर्हि तस्य राजा चिरं वर्षशतं जीविष्यति। राजलक्ष्मीरपि तेन सह सुखं स्थास्यति इति। एवं कठिनम् उपायं संसूच्य राजलक्ष्मीः वीरवरं किं कर्तव्यमूढं कृत्वा अदृश्या भवति। गुप्ततया वीरवरम् अनुसरन् राजापि तयोः संवादं शृणोति। अथ राजपुत्रो वीरवरो स्वावासं गत्वा निद्रालसां पत्नीं पुत्रं दुहितरञ्च प्रबोधयत्। अखिलराजलक्ष्मीसंवादं च अवर्णयत्। चित्रं पश्यन्तु। चित्रे वीरवरः स्वपत्न्या पुत्रेण पुत्र्या च सह वार्तालापं कुर्वन् अस्ति। पृष्ठसंख्या 25+100। शक्तिधरः कोष्टके तच्छ्रुत्वा सानन्दम्। हे पिता, जानाम्यहं भवतः सर्वप्रियं वस्तु तद् अहमेव भवतः प्रियतमः इति सर्वविदितः। धन्योऽहं स्वामी जीवितरक्षणार्थं यदि विनियुक्तः तत् कोऽधुना विलम्बस्तात्। एवं विधे कर्मणि राष्ट्रस्य राज्ञश्च हिताय मम सर्वस्वविनियोगः परमश्लाघ्यः। यतः धनानि जीवितञ्चैव परार्थे प्राज्ञ उत्सृजेत्। सन्निमिते वरं त्यागो विनाशे नियते सति। वेदरता यद्येवम् अस्मत्कुलोचितं नाचरितव्यं तर्हि गृहीतस्वामिवर्तनस्य कथं निस्तारो भवेत्। वीरवती धन्याहं यस्य ईदृशो जनको भ्राता च तत्कथं विलम्ब्यते। एषः एव गृहीतस्वामिवर्तनस्य निस्तारस्य उपायः। कोष्टके ततस्ते सर्वे सर्वमङ्गलाय आयतनं गताः। वीरवरः देवी पूजां विधाय भगवति प्रसीद विजयतां महाराजः शूद्रकः गृह्यताम् एष मदत्त उपहारः। वीरवरः कोष्टके स्वगतम्
कृतो मया गृहीतस्वामी वर्तनस्य निस्तारो स्वपुत्रसमर्पणेन। अधुना पुत्रवियुक्तस्य मे जीवनं निष्फलम्। कोष्ठके ततः सः आत्मानमपि देव्यै समर्पितवान्। ततस्तस्य पत्न्या दुहित्रा च तदेवाचरितम्। राजा शूद्रकोऽपि तेषां सर्वेषां सर्वमेतद् आचरितं तद्दृश्य एव आलोकयत्। चित्रं पश्यन्तु, देव्याः मन्दिरे वीरवरः स्वपरिवारेण सह अस्ति, तथा च स्वात्मानं देवीं समर्पयति। तथा च पृष्ठे, वृक्षस्य पृष्ठे राजा शूद्रकः सर्वं पश्यन्नेव अस्ति। पृष्ठसङ्ख्या 26+100। ततो असौ व्यचिन्तयत्, जायन्ते च म्रियन्ते च मादृशाः क्षुद्रजन्तवः, अनेन सदृशो लोके न भूतो न भविष्यति। तदेतत् परित्यक्तेन मम राज्येनापि किं प्रयोजनम्? कोष्ठके देवीं प्रति प्रकटयन्, हे मात, सर्वमङ्गले गृहाण मे सर्वस्वं, नेष्ठं मे राज्यं न च जीवितं वा। देवी कोष्ठके ततः प्रत्यक्षीभूतया भगवत्या सर्वमङ्गलया राज्ञः करं धृत्वा, वत्स, प्रसन्ना भवामि त्वयि अलं साहसेन, नेदानीं राज्यभङ्गस्ते भविष्यति। राजा कोष्ठके साष्टाङ्गं प्रणिपत्य, भगवति, न मे प्रयोजनं राज्येन जीवितेन वा। यदि मयि कृपा भगवत्या जाता, तदा ममायुः शेषेणापि प्रत्यावर्तेत राजपुत्रो वीरवरः सह पुत्रेण पत्न्या दुहित्रा च। अन्यथा मया यथा प्राप्ता गतिर्गन्तव्या जगदम्ब। देवी वत्स, अनेन ते सत्त्वोत्कर्षेण भृत्यवात्सल्येन च परं प्रीतास्मि। तद्गच्छ, विजयी भव। अयमपि सपरिवारो जयतु, राजपुत्र आदर्शचरितो वीरवरः। ततो देवी गता दर्शनम्। ततो वीरवरः सपरिवारो सानन्दं स्वगृहं गतः। नृपतिरपि सर्वेषाम् अदृश्य एव स्वप्रसादं प्रविशत्। अन्यद्युः वीरवरोऽपि पुनः द्वारी सेवानिरतो अभवत्। राजा कोष्ठके तं वीक्ष्य, का वार्ता राजपुत्र? वीरवरः, देव, सा रोदनपरा नारी मद्दर्शनात् अदृश्यतां गता, न हि कापि वार्ता अन्या। स्वामिन्, ततः परमां प्रीतिं गतो महीपतिस्तस्मै प्रायच्छत् समग्रकर्णाटप्रदेशं राजपुत्राय वीरवराय। चित्रे राज्ञः तथा वीरवरस्य वार्तालापं दृश्यं विहितमस्ति। पृष्ठसङ्ख्या 27+100। वयं शब्दार्थान् जानीमः। अत्र पञ्चकोष्ठाः सन्ति। प्रथमे कोष्ठे शब्दः, द्वितीये कोष्ठे अर्थः, तृतीये हिन्दी, चतुर्थे इंग्लिश, पंचमे मातृभाषया अर्थं लिखत। शब्दः आवासम्, अर्थः गृहम्, हिंदी घर, इंग्लिश हाउस, स्वमातृभाषायां लिखत। शब्दः निद्रालसाम्, अर्थः निद्राप्रभावेण आलस्ययुक्तां, हिंदी नींद के कारण अलसाई हुई को। इंग्लिश टू द लैन्यूशिंग ड्यू द स्लीपनेस, स्वमातृभाषायां लिखत। शब्दः दुहितरम्, अर्थः पुत्रीं, हिंदी बेटी को, इंग्लिश
डॉटर स्वमातृभाषायां लिखत। शब्दः अवर्णयत् अर्थः वर्णनम् अकरोत् हिंदी वर्णन क्रिया। इंग्लिश डिस्क्राइब्ड स्वमातृभाषायां लिखन्तु। शब्दः सानन्दम् अर्थः प्रसन्नतया हिंदी प्रसन्नता के साथ। इंग्लिश हैप्पीली स्वमातृभाषायां लिखत। शब्दः आह अर्थ अकथयत् हिंदी कहा। इंग्लिश सेड स्वमातृभाषायां लिखत। शब्दः विनियोगः अर्थः नियुक्तिः हिंदी नियुक्त। इंग्लिश यूटिलाइजेशन स्वमातृभाषायां लिखत। शब्दः परमश्लाघ्यः अर्थः अत्यंतं प्रशंसनीयः हिंदी परम प्रशंसा के योग्य। इंग्लिश मोस्ट एप्रिशिएबल स्वमातृभाषायां लिखत। शब्दः उत्सृजेत अर्थः त्यक्तव्यम हिंदी त्यागना चाहिए। इंग्लिश शुड सैक्रिफाइस स्वमातृभाषायां लिखत। शब्दः सन्निमिते अर्थः समुपयुक्ते कारणे हिंदी बहुत अच्छा कारण होने पर। इंग्लिश हैविंग गुड कॉज स्वमातृभाषायां लिखत। शब्दः वरम अर्थः श्रेयस्करम हिंदी प्रशंसनीयम। इंग्लिश प्रेजवर्दी स्वमातृभाषायां लिखत। शब्दः ब्रवीति अर्थः वदति हिंदी कहता है। इंग्लिश सेज स्वमातृभाषायां लिखत। शब्दः आचरितव्यम अर्थः आचरणीयम हिंदी आचरण करना चाहिए। इंग्लिश शुड फॉलो स्वमातृभाषायां लिखत। शब्दः निस्तारः कोष्ठके ऋणाद विमुक्तिः हिंदी चुकाना। इंग्लिश रिपे स्वमातृभाषायां लिखत। शब्दः आयतनम अर्थः परिसरः हिंदी आंगन। इंग्लिश कोर्टयार्ड स्वमातृभाषायां लिखत। शब्दः गृह्यताम् अर्थः स्वीकुरु हिंदी स्वीकार करो। इंग्लिश एक्सेप्ट स्वमातृभाषायां लिखत। पृष्ठ संख्या 28+100। अत्रापि पञ्चकोष्ठाः सन्ति। प्रथमे कोष्ठे शब्दः, द्वितीये अर्थः, तृतीये हिंदी, चतुर्थे इंग्लिश, पंचमे मातृभाषायाम् अर्थं लिखत। शब्दः प्रयोजनम् अर्थः लक्ष्यं हिंदी उद्देश्य। इंग्लिश पर्पस स्वमातृभाषायां लिखत। शब्दः उत्क्षिप्तः अर्थः उत्थापितः हिंदी उठाया गया। इंग्लिश लिफ्टेड अपवर्ड स्वमातृभाषायां लिखत। शब्दः प्रत्यक्षीभूतया अर्थः प्रत्यक्ष रूपेण विराजमानया हिंदी प्रत्यक्ष रूप से उपस्थित के द्वारा। इंग्लिश बाय द वन हु हैज बिकम मैनिफेस्ट स्वमातृभाषायां लिखत। शब्द सर्वोत्कर्षेण अर्थः सत्वगुणस्य पराकाष्ठया हिंदी सत्वगुण की पराकाष्ठा से। इंग्लिश बाय द एक्सीलेंस ऑफ प्यूरिटी स्वमातृभाषायां लिखत। शब्दः राज्यभंगः अर्थः राज्यनाशनम् हिंदी राज्य का नाश। इंग्लिश डाउनफॉल ऑफ द अंपायर स्वमातृभाषायां लिखत। शब्दः
सर्वोत्कर्षेण अर्थः सत्वगुणस्य पराकाष्ठया। हिंदी सत्वगुण की पराकाष्ठा से। इंग्लिश बाय द एक्सीलेंस ऑफ प्योरिटी। स्वमातृभाषायां लिखत। शब्दः वात्सल्येन अर्थः स्नेहेन। हिंदी वात्सल्य भाव से। इंग्लिश विथ अफेक्शन। स्वमातृभाषायां लिखत। शब्दः उक्त्वा अर्थः कथयित्वा। हिंदी कहकर। इंग्लिश आफ्टर सेइंग। स्वमातृभाषायां लिखत। शब्दः प्रासादम् अर्थः राजभवनम्। हिंदी राजभवन। इंग्लिश पैलेस। स्वमातृभाषायां लिखत। शब्दः भूपालः अर्थः राजा। हिंदी राजा। इंग्लिश किंग। स्वमातृभाषायां लिखत। अत्र इदम् अवधेयम् वाच्यं त्रिविधम्। प्रथमं कर्तृवाच्यं, द्वितीयं कर्मवाच्यं, तृतीयं भाववाच्यं। प्रथमं कर्तृवाच्यं। कर्तृवाच्ये वाक्ये कर्तृपदस्य प्रथमा विभक्तिः भवति, क्रियापदं कर्तृपदानुसारी च भवति। अर्थात् क्रियापदस्य पुरुषः वचनं च कर्तृपदस्य अनुसारेण भवति। वाक्ये कर्मपदम् अस्ति चेत् तस्य द्वितीया विभक्तिः भवति। पृष्ठसंख्या 29+100। यथा बालकः ग्रामं गच्छति। त्वं ग्रामं गच्छसि। अहं ग्रामं गच्छामि। अत्र दक्षिणभागे कश्चन बालकः मार्गे गच्छनस्ति। बालकाः ग्रामं गच्छन्ति। यूयं ग्रामं गच्छथ। वयं ग्रामं गच्छामः। अत्र उदाहरणरूपेण चित्रमपि अस्ति। चित्रे पश्यन्तु, त्रयः बालकाः मार्गे गच्छन्तः सन्ति। कर्मवाच्यं। कर्मवाच्ये कर्तृपदस्य तृतीया विभक्तिः, कर्मपदस्य प्रथमा विभक्तिः तथा च क्रियापदं कर्मपदानुसारी भवति। अर्थात् क्रियापदस्य पुरुषः वचनं च कर्मपदस्य अनुसारेण भवति। यथा बालकेन ग्रामः गम्यते। त्वया ग्रामः गम्यते। मया ग्रामः गम्यते। बालकेन ग्रामाः गम्यन्ते। युष्माभिः ग्रामाः गम्यन्ते। अस्माभिः ग्रामाः गम्यन्ते। अत्र उदाहरणरूपेण एकं चित्रमस्ति। तत्र कश्चन बालकः मार्गे ग्रामं गच्छनस्ति। पृष्ठसंख्या 63+100। अत्र ध्यातव्यं यत् कर्मवाच्ये कर्मपदस्य प्रथमा विभक्तिः, कर्तृपदस्य च तृतीया विभक्तिः भवति। क्रियापदस्य रूपं, धातुः, योगं, यः, योगम् आत्मनेपदं भवति। यथा गम कोष्ठके धातु योग य योग ते कोष्ठके आत्मनेपद प्रत्ययः समानं गम्यते। एवं पठ्यते, लिख्यते, खाद्यते इत्यादीनि यकार सहितानि भाव कर्मवाचक क्रियापदानि भवन्ति। भाववाच्यम्। अकर्तृवाच्यवाक्ये यदि कर्मपदस्य अभावः भवति तर्हि भाववाच्यस्य प्रयोगः भवति। तदा कर्तृपदस्य तृतीया विभक्तिः भवति। क्रियापदस्य च केवलम् एकमेव अपरिवर्तनीयं रूपं भवति। तच्च प्रथमपुरुषस्य एकवचनं रूपं। यथा बालकेन हस्यते, बालकैः हस्यते, त्वया हस्यते, युष्माभिः हस्यते। अत्र पश्यन्तु, दक्षिणप्रदेशे कश्चन बालकः
स्थित्वा हसन् अस्ति। मया हस्यते, अस्माभिः हस्यते इत्यमेव। अत्र पश्यन्तु, वामभागे त्रयः बालकाः मिलित्वा स्थित्वा च हसन्तः सन्ति। अत्र ध्यातव्यं यत् हस्यते इति क्रियापदं कर्तृपदानां परिवर्तने अपि अपरिवर्तनीयं भवति। इदमपि ध्यातव्यं यत् केचन धातवः सर्वदा अकर्मकाः भवन्ति, यथा हस्, क्रन्द, स्था, स्ना, शी, भू इत्यादयः। पृष्ठसंख्या 31+100। अभ्यासात् जायते सिद्धिः। प्रथमः प्रश्नः। निम्नलिखितेषु वाक्येषु रक्तवर्णीयानि स्थूलपदानि आधृत्य पृष्ठनिर्माणं कुरुत। क. वीरवरो पत्नीं पुत्रं दुहितरं च प्रबोधयत्। रक्तवर्णे अस्ति वीरवरः, रिक्तस्थानं पूरयत। ख. ततस्ते सर्वे सर्वमङ्गलाया आयतनं गताः। रक्तवर्णे अस्ति सर्वमङ्गलाय, रिक्तस्थानं पूरयत। ग. वीरवरः वर्तनस्य निस्तारं पुत्रोत्सर्गेण अकरोत्। रिक्तस्थानं पूरयत। घ. राजा स्वप्रसादं प्राविशत्। रक्तवर्णे अस्ति स्वप्रसादं, रिक्तस्थानं पूरयत। ङ. महीपतिः वीरवराय समग्र कर्णाटप्रदेशम् अयच्छत्। रक्तवर्णे अस्ति वीरवराय, रिक्तस्थानं पूरयत। द्वितीयः प्रश्नः। अधोलिखितान् प्रश्नान् उत्तरत। क. वीरवरः किम् अवर्णयत्। रिक्तस्थानं पूरयत। ख. प्राज्ञः धनानि जीवितञ्च केभ्यः उत्सृजेत्। रिक्तस्थानं पूरयत। ग. केन सदृशः लोके न भूतो न भविष्यति। रिक्तस्थानं पूरयत। घ. का अदृश्या अभवत्। रिक्तस्थानं पूरयत। ङ. सपरिवारः वीरवरः कुत्र गतवान्। रिक्तस्थानं पूरयत। पृष्ठसंख्या 32+100। तृतीयः प्रश्नः। अधोलिखितेषु वाक्येषु रक्तवर्णीयपदानि केभ्यः प्रयुक्तानि इति उदाहरणानुगुणं लिखत। उदाहरणम्। धन्यः अहं स्वामिजीवितरक्षार्थं विनियुक्तः। रक्तवर्णे अस्ति अहं, रिक्तस्थाने विहितमस्ति शक्तिधराय। क. भगवति न मे प्रयोजनं राज्येन जीवितेन वा। रक्तवर्णे अस्ति मे, रिक्तस्थानं पूरयत। ख. वत्स अनेन ते सत्त्वोत्कर्षेण भृत्यवात्सल्येन च परं प्रीतास्मि। रिक्तस्थानं पूरयत। रक्तवर्णे अस्ति ते। ग. धन्याहं यस्या ईदृशो जनको भ्राता च। रक्तवर्णे अस्ति यस्या, रिक्तस्थानं पूरयत। घ. तदेतत् परित्यक्तेन मम राज्येनापि किं प्रयोजनं। रक्तवर्णे अस्ति मम, रिक्तस्थानं पूरयत। ङ. अयम् अपि सपरिवारो जीवतु। रक्तवर्णे अस्ति अयम्, रिक्तस्थानं पूरयत। चतुर्थः प्रश्नः। उदाहरणानुसारं निम्नलिखितानि वाक्यानि अन्वयरूपेण लिखत। यथा कृतो मया गृहीतस्वामिवर्तनस्य निस्तारो स्वपुत्रोत्सर्गेण। गृहीतस्वामिवर्तनस्य निस्तारो मया स्वपुत्रोत्सर्गेण कृतः।
एवं रूपेण क नेदानीं राज्यभङ्गस्ते भविष्यति रिक्तस्थानं पूरयत। ख तेन पातितं स्वशिरः स्वकरस्थखड्गेन रिक्तस्थानं पूरयत। ग तदा ममायुः शेषेणापि जीवतु राजपुत्रो वीरवरः सह पुत्रेण पत्न्या दुहित्रा च रिक्तस्थानं पूरयत। घ तत्क्षणादेव देवी गता अदर्शनं रिक्तस्थानं पूरयत। ग महीपतिस्तस्मै प्रायच्छत् समग्रकर्णाटकप्रदेशं राजपुत्राय वीरवराय रिक्तस्थानं पूरयत। च जायन्ते च म्रियन्ते च मादृशः क्षुद्रजन्तवः रिक्तस्थानं पूरयत। पृष्ठसंख्या 33+100। पञ्चमः प्रश्नः उदाहरणानुगुणम् अधोलिखितानां पदानां पदच्छेदं कुरुत। यथा यथेवमस्मत् कुलोचितं, यदि एवम् अस्मत् कुलोचितं रिक्तस्थाने विहितमस्ति। सत्वोत्कर्षेण रिक्तस्थाने अस्ति सत्व उत्कर्षेण। एवं रूपेण क गृहीतस्वामिवर्तनस्य रिक्तस्थानं पूरयत। ख निस्तारोपायः रिक्तस्थानं पूरयत। ग गुह्यतामेष रिक्तस्थानं पूरयत। घ स्वपुत्रोत्सर्गेण रिक्तस्थानं पूरयत। ग स्वकरस्थखड्गेन रिक्तस्थानं पूरयत। च तदेतत्परित्यक्तेन रिक्तस्थानं पूरयत। छ स्वशिरच्छेदनार्थमुत्क्षिप्तः रिक्तस्थानं पूरयत। ज मद्दर्शनाददृश्यतां रिक्तस्थानं पूरयत। झ तत्क्षणादेव रिक्तस्थानं पूरयत। ञ लब्धजीवितः रिक्तस्थानं पूरयत। षष्ठः प्रश्नः क उदाहरणानुगुणं पाठगतानि पदानि अधिकृत्य सन्धियुक्तपदैः रिक्तस्थानानि पूरयत। यथा स्व योगम् आवासं रिक्तस्थाने विहितमस्ति स्वावासम् एवं रूपेण लिखन्तु। तत् योगं श्रुत्वा रिक्तस्थानं पूरयत। दुहितरं योगं च रिक्तस्थानं पूरयत। धन्यः योगम् अहं रिक्तस्थानं पूरयत। जीवितं योगं च योगम् एव रिक्तस्थानं पूरयत। विलम्बः योगं तात रिक्तस्थानं पूरयत। क योगम् अधुना रिक्तस्थानं पूरयत। च योगं नाचरितव्यं रिक्तस्थानं पूरयत। धन्या योगम् अहं रिक्तस्थानं पूरयत। निस्तारः योगम् उपायः रिक्तस्थानं पूरयत। वीरवरः योगम् अवदत् रिक्तस्थानं पूरयत। ततः योगम् असौ रिक्तस्थानं पूरयत। ततः योगं ते रिक्तस्थानं पूरयत। ख निम्नलिखितपदानां सन्धिच्छेदं कुरुत। शूद्रकोऽपि रिक्तस्थानं योगं रिक्तस्थानं पूरयत। पुनर्भूपालेन रिक्तस्थानं योगं रिक्तस्थानं पूरयत। महीपतिस्तस्मै रिक्तस्थानं योगं रिक्तस्थानं पूरयत। प्रायच्छत् रिक्तस्थानं योगं रिक्तस्थानं पूरयत। नृपतिरपि रिक्तस्थानं योगं रिक्तस्थानं पूरयत। सर्वेषामदृश्य
रिक्तस्थानं योगं रिक्तस्थानं पूरयत। वार्तान्या रिक्तस्थानं योगं रिक्तस्थानं पूरयत। राज्यभङ्गस्ते रिक्तस्थानं योगं रिक्तस्थानं पूरयत। गतिर्गन्तव्या रिक्तस्थानं योगं रिक्तस्थानं पूरयत। इत्युक्त्वा रिक्तस्थानं योगं रिक्तस्थानं पूरयत। नेदानीं रिक्तस्थानं योगं रिक्तस्थानं पूरयत। प्रीतास्मि रिक्तस्थानं योगं रिक्तस्थानं पूरयत। अत्र पश्यन्तु, चित्रे पुटस्य एकस्मिन् पार्श्वे राजा, अन्यस्मिन् पार्श्वे च वीरवरः अस्ति। पृष्ठसङ्ख्या 35+100। सप्तमः प्रश्नः। अधोलिखितानि कथनानि कथायाः घटनानुसारं लिखत। क. सर्वं दृष्ट्वा राजा शूद्रकः अपि सर्वस्वसमर्पणार्थं सिद्धः अभवत्। ख. पितुः वार्तां श्रुत्वा शक्तिधरः प्रसन्नतया स्वस्य समर्पणार्थं सिद्धः अभवत्। ग. प्रातः राजा वीरवरम् अपृच्छत्, ह्यः रात्रौ किम् अभवत्? घ. वीरवरो गृहं गत्वा पत्नीं पुत्रं पुत्रीं च प्रावोधयत्, सर्वां च वार्ताम् अकथयत्। ग. वीरवरेण उक्तं, स्वामिन्, न कापि वार्ता, सा नारी अदृश्य अभवत्। च. भगवती प्रसन्ना अभवत्, भगवत्याः कृपया सर्वे जीवितवन्तः। छ. वीरवरः परिवारेण सह सर्वस्वसमर्पणम् अकरोत्। रिक्तस्थानानि पूरयन्तु। अत्र पश्यन्तु, चित्रे दक्षिणभागे वीरवरः करबद्धपुरस्सरं स्थितः। योग्यताविस्तरः। प्रथमः, श्लोकानां पदच्छेदम् अन्वयं भावार्थं च पठत स्मरत च। धनानि जीवितञ्चैव परार्थे प्राज्ञ उत्सृजेत्, सन्निमित्ते वरं त्यागो विनाशे नियते सति। पदच्छेदः। धनानि जीवितं च एव परार्थे प्राज्ञः उत्सृजेत्, सन्निमिते वरं त्यागो विनाशे नियते सति। अन्वयः। प्राज्ञः धनानि जीवितं चैव परार्थे उत्सृजेत्, विनाशे नियते सति, सन्निमित्ते त्यागो वरम्। भावार्थः। परोपकारार्थं बुद्धिमान् सम्पदां जीवनं च त्यक्तुं सिद्धः भवेत्, यतः शरीरस्य नाशः तु भवति एव, अतः तस्य सत्कार्यार्थं त्यागः श्रेष्ठः खलु। पृष्ठसङ्ख्या 36+100। जायन्ते च म्रियन्ते च मादृशाः क्षुद्रजन्तवः, अनेन सदृशो लोको न भूतो न भविष्यति। पदच्छेदः। जायन्ते च म्रियन्ते च मादृशाः क्षुद्रजन्तवः, अनेन सदृशः लोके न भूतः न भविष्यति। अन्वयः। मादृशाः क्षुद्रजन्तवः जायन्ते च म्रियन्ते च लोके, अनेन सदृशः न भूतः न भविष्यति च। भावार्थः। मत्सदृशाः अल्पाः जन्ममृत्युं च प्राप्नुवन्ति, एतादृशः जनः तु लोके पूर्वं न जातः न अग्रे भविष्यति च। द्वितीयः। क. सुभाषितानि पठत स्मरत च। यथा चतुर्भिः कनकं परीक्षते, निघर्षणच्छेदनतापताडनैः, तथा चतुर्भिः पुरुषः परीक्षते,
कुलेन शीलेन गुणेन कर्मणा कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गोऽस्त्वकर्मणि यो हि स्वधर्मनिरतः स तेजस्वी भवेदिह विना स्वधर्मान्न सुखं स्वधर्मो हि परं तपः। ख अकर्मकधातुलक्षणम् धातोरर्थान्तरे वृत्ते धात्वर्थेनोपसंग्रहात् प्रसिद्धेर्विविक्षातः धातोरकर्मिका क्रिया। परियोजनाकार्यम् पाठस्य कथाधारेण सरलसंस्कृतेन एकं नाटकं रचयत तस्य मञ्चनं च कुरुत। अत्र पश्यन्तु श्लोकपठन्तः कश्चन पुरुषस्य चित्रम् इति 11 पाठः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः प्रसीदरञ्जनमेहरः। ध्वन्याङ्कनं मोहम्मद् फैजान् खान्। निर्माणसहयोगः सौम्यमलिक्। निर्देशनं तथा निर्माणं विमलेशचौधरी। एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।